सूर्यकोटि सूर्यकोटि समप्रभा समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सर्वदा। या तुषार घनसार पाण्डुरा या शुभ्रवस्त्र परिधान भासुरा काक्षपीक्वलित मग्न मानसा शारदा दिशतु मे शिवं सदा। कवीन्द्रपक्षानधिरोह्य नित्यं या विस्फुरितस्खलित प्रचारा सा शेषवृन्दारकवृन्दवन्द्या सरस्वती यक्षतु वाञ्छितं नः। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। हेलो फोन कर दो। सरस्वती वंदनां कुर्वन्तु। या कुन्देतु धवला या शुभ्रवस्त्रवता या वीरावरदण्डमण्डितकरा या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिः देवैः सदा वन्दिता क्षमां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारसार परमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीं भवयदां जाड्यान्धकारपहां हस्ते स्फाटिकमालिकां विदधति पद्मासने संस्थिता वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। धन्यवादः। हरि ओम नमो नमः। नमो नमः। नमो नमः महोदय। सादप्रणाम। नमो नमः। सर्वेभ्यः नमो नमः। सर्वेषां स्वागतम्। अत्र नमो नमः। प्रणाम सर। प्रतिदिनम् आगच्छन्तु, नमो नमः। पठन्तु, ध्यानेन पठन्तु। आम पठान महोदय। संस्कृत भाषा सम्बन्धे किं वदति? जितेन्द्रजी वदतु वदतु। आम आम वदामि। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता क्षमां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्मविचारसार परमां माद्यां जगद्व्यापिनी हस्ते पद्मासने वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। नमो नमः महोदय। नमो नमः।
अस्तु अन्यत् किमपि संस्कृत श्लोकं संस्कृत भाषायाः महत्त्वं कश्चित् वक्तुम् इच्छति वदेत्। संस्कृत भाषा मधुरा भाषा संस्कृत भाषायाम् अस्माकं प्राचीन भाषा अस्ति। ग्रन्थाः निबद्धाः सन्ति। संस्कृत भाषायां सर्वे प्राचीन ग्रन्थाः पूर्वजैः संस्कृत भाषायां निबद्धाः। अस्माभिः अध्येतव्या। यः यदा वदति तदा एव माइक उद्घटितं न भवतु। अपने अपने माइक को बंद रखें। अश्वनी दुबे। हाँ सर। हाँ, माइक को बंद रखें। हाँ, यदा अवसरः आगच्छति, जब आप लोगों को बोलने की जरूरत होगी तो अपना माइक खोलेंगे, जरूरत न होने पर माइक को बंद रखेंगे। एक ही साथ अगर 2-3 माइक खुला है तो ये ध्वनि स्पष्ट नहीं आती है। इसलिए आप सब माइक को अपने पास रखें। जब बोलने की जरूरत हो, जितने समय तक बोलें उतने समय की खोलें, नहीं तो माइक को बंद रखें। हाँ, विपिन कुमार जी का माइक खुला हुआ है, बंद रखें। माइक को बंद रखें। 41848415 हाँ SBI राहुल कुमार। बहुत ऐसे लोग आ जा रहे हैं जो बिगाड़ते। चलो जल्दी चलो। तो अनावश्यक न खोलें, नहीं तो ध्वनि प्रतिध्वनित हो रही है और स्पष्ट आवाज आपको नहीं प्राप्त होगी। जय सिया राम। हाँ, मध्ये अस्तु, राम राम। परंतु इदानीं कक्षा मध्ये कक्षायाः नियमाः। अपने माइक को तभी खोलेंगे जब आपको बोलने के लिए कहा जाए, अन्यथा केवल चलें हम देखते हैं। आज संस्कृत भाषा के महत्व पर कोई बोलेंगे, 2-4 शब्द प्रकाश डालें।
संस्कृत भाषायाः महत्त्वम्। संस्कृत भाषा देववाणी है। हाँ, संस्कृत भाषा देवों की भाषा है। संस्कृत भाषा ये विश्व की एक ऐसी भाषा है जिसमें चरित्र के बारे में भी बताया जाता है। हाँ। जितेंद्र मिश्र जी वदतु। जितेंद्र मिश्र इदानीं आम् स्वविचारान् संस्कृतेन प्रकटयतु। आम् मम जीवने संस्कृतस्य बहवः आवश्यकता अस्ति। संस्कृतस्य मूल अर्थ संस्कार भविष्यति। यदा मम वेदपुराणे बहवः शब्दाः सन्ति संस्कृतस्य कृते ज अहं न जानन्ति। इदानीं समये तो संस्कृतस्य बहवः जनाः अर्थाः न जानन्ति। इदानीं समये यदि येन प्रकारेण रेलयानं भवति ददामि। रेलयानम् अस्ति, यदि यदा रेलयानं मध्ये पहिया नास्ति तो रेलयानं न चलति। येन प्रकारेण यः मानवः संस्कृतस्य विषये न जानन्ति तस्य जीवनम् अधूरा अस्ति। अस्तु, संस्कृतस्य महत्त्वम् अस्ति। अस्माकं भारतीया संस्कृतिः तदा एव सुरक्षिता यदा वयं संस्कृतेन व्यवहरामः। संस्कृते अस्माकं रुचिः तु अस्ति, परन्तु संस्कृतव्यवहारः न्यूनः अभवत्। अतः संस्कृतव्यवहारवर्धनाय अस्माभिः प्रयासः करणीयः। निरन्तरं संस्कृतसम्भाषणस्य ह्रासः अभवत्। अतः संस्कृते अस्माकं काठिन्यम् अनुभूयते अस्माभिः। तो वस्तुतः संस्कृतं कठिनं नास्ति। संस्कृतम् अति सरलं मधुरं, परन्तु संस्कृतस्य व्यवहारः वर्धनीयः। यदा संस्कृतेन वयं वदामः संस्कृतस्य व्यवहारः वर्धते, तदा संस्कृतग्रन्थाः बहु सरलाः प्रतीयन्ते। एक तु संस्कृतसम्भाषणकर्ता एव न्यूनाः सन्ति, कर्तारः न्यूनाः। तो संस्कृतसम्भाषणकर्तारः भवन्तु, संस्कृतेन वदन्तु। यदि आरम्भे अशुद्धं भवति चिन्ता मास्तु। अतः लघु लघु संस्कृतवाक्यं रचयतु, चिन्तयतु, वदतु। तो संस्कृतं वदतु। संस्कृत अध्ययनेन अस्माकं बहु लाभः। सर्वासां भाषाणां जननी संस्कृतम् एव अस्ति। अतः ये वदन्ति आधुनिक युगे तु आंग्लेन विना कार्यं न चलति, तो आंग्लमेव तु सम्यक् रूपेण न जानन्ति ते। मूलं यदि न सिञ्चामः तर्हि कुतः पुष्पं, कुतः फलम्। विश्वस्य सर्वाः भाषाः संस्कृताधारिताः सन्ति। तो संस्कृत भाषायाः बहु महत्त्वम् अस्ति। अतः अस्माभिः प्रयत्नः करणीयः। संस्कृत एका उक्तवती, मम बुद्धौ संस्कृतं न आगच्छति। भवान् किं वदति, अहं न अवगच्छामि, समझ में नहीं आ रहा। एवं न आगच्छति कि संस्कृतस्य व्यवहारः भवत्याः नास्ति, भवतः नास्ति। अतः धैर्यं धरतु। शनैः शनैः बारंबारं अभ्यास द्वारा संस्कृतस्य अवबोधनं भविष्यति। एवं पलायनं न करोतु। युद्धक्षेत्रात् वयं पलायनं कुर्मः,
तो युद्ध क्षेत्रात् पलायनस्य आवश्यकता नास्ति। वारं वारं निरन्तरं प्रयासं कुर्मः यथा कच्छपः शनैः शनैः चलित्वा जयं प्राप्तवान्, परन्तु शशकः बहुवेगेन अपि चलित्वा पराजयं स्वीकृतवान्। तदा वयं जानीमः यदि वयं सुमनसा संकल्पं कुर्मः अस्माभिः संस्कृतं पठितव्यम्, संस्कृतं पठितव्यम्, संस्कृतग्रन्थाः पठनीयाः, शनैः शनैः भविष्यति। इदानीं तु आरम्भः अस्ति, केचन एवं अत्र आगतवन्तः सन्ति येषां ज्ञानस्तरं न्यूनम् अस्ति, तो तेषां बुद्धौ न आगच्छति। केचन एतादृशाः सन्ति कि तेषां किञ्चित् किञ्चित् बुद्धौ आगच्छति, और केचन एव सन्ति अधिकम् अपि ज्ञानं धरन्ति। तो समानता नास्ति ज्ञान स्तरस्य। अतः धैर्यं धरतु, धैर्येण सर्वं कार्यं सिद्ध्यति। धैर्यम् अस्माकं गुणः भवेत्। तो पलायनं न करो। वारं वारं यदि वक्ता अस्ति तर्हि ध्यानेन शृणोतु। भाषायाः 4 सोपानानि भवन्ति, 4 सीढ़ियां। प्रथमम् अस्ति श्रवणम्। श्रवण संस्कार इदानीं चलति। तो भाषणम्, यदा माता किंचित वदति तो शिशुः प्रथमं किं करोति? श्रवणं करोति। तो श्रवण संस्कारः जायते। श्रवणम् अर्थात श्रावं श्रावं सः बालकः, सः शिशुः शनैः शनैः अनुकरणं करोति। माता कथं वदति? मातुः वचनम् अनुसृत्य स शनैः शनैः प्रयत्नं करोति, अहमपि वदामि। तो सः शिशुः अपि वदति। तोतरी भाषायाम् अपि वदति, परन्तु वदति अशुद्धं वदति, परन्तु वदति। शनैः शनैः परिष्कारः भवति, संस्कारः आगच्छति, भाषायां संस्कारः। अतः कालान्तरे शिशुः अपि सम्यक् रूपेण वदति। शिशुः यदा वर्धते, तस्य अभ्यासः यदा वर्धते, शनैः शनैः सुन्दर रूपेण वक्तुं समर्थः भवति। तदैव भवन्तः अपि शनैः शनैः संस्कृतेन वक्तुं समर्थाः अवश्यमेव भविष्यन्ति। तो प्रथम कार्यम् अस्ति ध्यानेन श्रवणम्, द्वितीय कार्यम् अस्ति तद अनुगुणं भाषणम्, श्रवणं भाषणम्, और तृतीय कार्यम् अस्ति ग्रन्थानां पठनम्, पुस्तकानां पठनम्। तो तृतीय स्तरे पठनम्, चतुर्थ स्तरे लेखनम्। तो प्रथम स्तरः ध्यानेन श्रवणम्, द्वितीय स्तरं भाषणम्, तृतीय स्तरं पठनम्, चतुर्थ स्तरं किं प्राप्नुमः? चतुर्थ स्तरं लेखनम् अन्ते लेखनम्। तो प्रथमं ध्यानेन श्रवणम्, कस्यचित् वार्तां ध्यानेन शृणुमः, तदा एव अस्माकं बुद्धौ आगच्छति कि किं वक्तव्यम् अस्ति। तो श्रवणकला अस्ति। जनाः ध्यानेन न शृण्वन्ति, अतः तेषां बुद्धौ न आगच्छति। जनाः यदा ध्यानेन शृण्वन्ति तदा स्मरणं भवति, स्मरणशक्तिः अपि वर्धते। अतः मनोयोगेन पठनीयम्। तो अस्माभिः तु संस्कृतस्य उदाहरणं प्रस्तुतव्यम् अस्ति, अतः अहं संस्कृतेन वदामि। पुनश्च यदा कदा हिंदी भाषायामपि वदामि।
तो अधिकाधिक संस्कृतेन व्यवहारः अस्माभिः अस्ति। चतुर्थांशः 75% तु संस्कृतेन 25% हिन्द्या अपि यदा काठिन्यम् अनुभूयते तदा। तो अन्ते कक्षा तो सप्तवादनतः अष्टवादनयोः पर्यन्तमेव चलति। पुनः अष्टवादनतः 9वादन द्वितीय लिङ्क् आगच्छति, द्वितीयस्तरीय एव। कक्षाद्वयं द्वितीयस्तरीयस्य एव अस्ति मम इदानीं। तो जनाः अद्यापि उपस्थितिः वर्धनीया अस्ति। तो सर्वे प्रतिदिनम् आगच्छन्तु, एवं न कि उद्घाटनम् अस्ति अतः एकदिनमेव, एकदिनेन कार्यं न चलति, प्रतिदिनम् आगन्तव्यं, पठितव्यम्, अवसरः अस्ति, सुअवसरः अस्ति। तो आरम्भं कुर्मः। वर्णानाम् अर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारौ वन्दे वाणी विनायकौ। भवानी शङ्करौ वन्दे श्रद्धा विश्वासरूपिणौ। याभ्यां विना न पश्यन्ति सिद्धा स्वान्तस्थमीश्वरम्। वन्दे बोधमयं नित्यं गुरुं शङ्कररूपिणम्। यमाश्रितो हि वक्रोऽपि चन्द्रः सर्वत्र वन्द्यते। सीताराम गुणग्राम पुण्यारण्य विहारिणौ। वन्दे विशुद्ध विज्ञानौ कवीश्वर कपीश्वरौ। उद्भव स्थित संहार कारिणीं क्लेशहारिणीं सर्वश्रेयस्करीं सीतां नतोऽहं राम वल्लभाम्। यन्मायावसवर्ति विश्वमखिलं ब्रह्मादिदेवासुरा। यत्सत्त्वादिविषयो भाति सकलं रज्जौ यथार्हेर्भ्रमः। यत्पादपलवमेकमेव हि भवाम्भोधे स्थितिर्षावताम्। वन्देऽहं तं शेषकारणपरं रामाख्यमीशं हरिम्। जय तु श्री राम। अस्तु, तो अद्य आरम्भः अस्ति। श्री गोस्वामी तुलसीदासेन अपि आरम्भे मङ्गलाचरणे वर्णानामर्थ सङ्घानाम् इति वाक्यम् उद्धृतम् अस्ति। तो वर्णानाम् अर्थ सङ्घानाम् अर्थात् समूहः। देवी मंगलानां च कर्तारौ, मंगलानां कर्तारः श्री गणेशः। वर्णानाम् अर्थ संघानां रसानां छन्दसामपि कर्तारः अर्थात् कर्त्री अस्ति सरस्वती देवी। तो सरस्वती ये मंगलानि स्तोत्राणि पब्लिशितव्यम् सब श्लोक। हाँ, तो कवीश्वरः अर्थात आदि कवि, और कपीश्वरः अर्थात श्री हनुमान जी। तो अत्र मम अभिप्रायः कि वर्णानां समूह विषये वयं चर्चयामः। तो वर्णानां समूहः उच्यते वर्णमाला। वर्णस्य माला, वर्णानां माला। तो वर्णः कः भवति अथवा वर्णाः के भवन्ति? वर्णानां अपरं नाम अस्ति अक्षरम्, और अर्थात न क्षरं क्षरति, न क्षरति अक्षरम्, अर्थात यस्य विनाशः कदापि न संभवति। तत् किं? ब्रह्म। अक्षरं नाम ब्रह्म। ब्रह्मणः विनाशः कदापि न भवति। तथैव यत्किमपि अस्माभिः
उच्चरितं भवति। ध्वनिः अपि परमाणुवत् अविनाशी अस्ति। ध्वनिः अविनाशी, अतः अक्षरम् अविनाशी ब्रह्मैव अस्ति। तो तस्य वर्णस्य विषये वयं चर्चयामः। वर्णानां समूहः वर्णमाला कथ्यते। वर्णाः द्विधा भवन्ति। प्रकारद्वयम्। प्रथम प्रकारः स्वराः, द्वितीयः प्रकारः व्यञ्जनानि। स्वराः के भवन्ति ये वर्णाः स्वयं सुशोभिताः भवन्ति, स्वयं राजन्ते, ते एव स्वराः। व्यञ्जनानि कानि भवन्ति? व्यञ्ज्यन्ते एभिः। एभिः अर्थात एभिः स्वरैः। एभिः स्वरैः यानि व्यञ्जनानि व्यञ्ज्यन्ते, यानि व्यञ्ज्यन्ते तानि व्यञ्जनानि कथ्यन्ते। तो वर्णानां भेदाः। भेद वर्ण द्विधा, वर्णाः द्विधा, स्वराः व्यञ्जनानि च। अग्रे चलामः। स्वराः। स्वराः के भवन्ति? का पठते? दृष्ट्वा पठनीयमस्ति। पठतु। जितेन्द्र मिश्रा, सत्यानंद जी। हाँ, सत्यानंद जी वदतु। अ इ उ रि ए। हाँ, पठतु पठतु। अ आ इ उ ऋ ए ओ औ। अ आ इ उ ऋ ए ऐ ओ औ। उत्तमम्। अङ्गः अत्र न लिखितम् अस्ति। अनुस्वार विसर्गः। अनुस्वार विसर्गौ अत्र न स्तः। अ आरभ्य औ पर्यन्तम् तो अ आरभ्य औ पर्यन्तम् स्वराः त्रयोदश गणना मध्ये। कथम्? अ आ इ उ रि लृ ए ऐ ओ औ। उच्चारणे ध्यानं देयम् अस्ति। अ ह्रस्व स्वरः अस्ति, अतः एकमात्रा कालः अपेक्षितः भवति। आ एकमात्रा कालः न, अपितु द्विमात्रा कालः अपेक्षितः दीर्घस्वरस्य उच्चारणे। तो ई अर्थात अधिकः कालः अपेक्षितः, द्विगुणितः कालः अपेक्षितः दीर्घ स्वरस्य उच्चारणे। अन्य कः पठति? आदित्य तिवारी जी पठति। पठतु। हाँ, पठतु। जितेन्द्र जी पठतु। यस्य इच्छा अस्ति पठतु। एकवारं स्वराः। आम् आम् पठामि।
अ आ आ आ इ ई उ ऊ रि री लृ ए ऐ ओ औ। उत्तमम्। अग्रे पश्यामः वर्णमाला वर्णाः अक्षराणि। तो वर्णाः भेदद्वयम् स्वराः व्यञ्जनानि। त्रयोदश स्वराः सन्ति, त्रयस्त्रिंशत् व्यञ्जनानि सन्ति। ह्रस्वस्वराः दीर्घस्वराः, अर्थात त्रयोदश स्वराणां मध्ये अपि ह्रस्वस्वराः के दीर्घस्वराः के। तो ह्रस्वस्वराः वदतु अश्वनी जी, अश्वनी दुबे जी वदति ह्रस्वस्वराणां विषये। अ आ इ इत्यादि सर्वं न वक्तव्यम्। अ इ उ एवं वक्तव्यम्। वदतु ह्रस्वस्वराः। महोदय अहं वदामि। आ इ इ उ रि लृ। चलो ठीक। विपिन कुमार जी वदति किम्? आ इ उ रि। लृ ह्रस्वरूपम् अस्ति। लृ केवलं ह्रस्व एव भवति, अर्थात दीर्घ रूपं न प्राप्यते लृ। अस्तु अग्रे व्यञ्जनानि दीर्घाः के अवशिष्टाः दीर्घाः सन्ति, यथा आ इ उ रि ए ऐ ओ औ। चत्वारः वर्णाः अपि दीर्घाः। तो दीर्घाः अष्ट भवन्ति, ह्रस्वाः पञ्च भवन्ति। पञ्च धनम् अष्ट समानं भवति, त्रयोदश स्वराः भवन्ति। पुनः व्यञ्जनानि वर्गीयाणि व्यञ्जनानि पञ्चविंशति भवन्ति। अवर्गीयाणि भवन्ति अष्टौ। तो त्रयस्त्रिंशत् भवन्ति। वर्गीयाणि धनम् अवर्गीयाणि। अवर्गीयाणि मध्ये अपि भेदद्वयम्। अन्तस्थवर्णा य र ल ऊष्माणः स श ष ह। चत्वारः वर्णा ऊष्माणः, चत्वारः अन्तस्थाः। तो अष्ट। अवर्गीयाणि अष्ट भवन्ति। अवर्गीयाणि पञ्चविंशति। कथं? क ख ग घ ङ पञ्चवर्णा। एकवर्गे पञ्चवर्णा। पञ्चवर्गाः भवन्ति। कवर्गः चवर्गः चछजय टवर्गः टठर तथधन पपम। एवं कथनेन किं भवति? पञ्चविंशति आगच्छन्ति वर्गीयाणि। स्वराः त्रयोदश ह्रस्वाः दीर्घाः अत्र पठन्तु। क पठति? रोहिणी, उदय शंकर जी पठतु। ज्योत्सना पठतु। अ इ उ रि लृ। तो पंच सन्ति। कति सन्ति? पंच। ह्रस्व स्वराः कति सन्ति? पंच सन्ति। पंच सन्ति। दीर्घाः अत्र पश्यन्तु, पठन्तु च। आदित्य जी वदतु। दीर्घस्वराः उच्चारणं करोतु। दीर्घस्वराणाम् उच्चारणं करोतु। हरि ओम महोदय। वदतु।
दीर्घस्वराणाम् उच्चारणं भवेत्। महोदय अहं वदामि महोदय। सत्यानंद जी वदतु। आ इ उ रि ए ऐ ओ औ। उत्तमम्। तो अष्टधन पंच त्रयोदश स्वराः भवन्ति। अग्रे व्यञ्जनानि त्रयस्त्रिंशत् वर्गीयाणि पञ्चविंशति अवर्गीयाणि अष्ट। कवर्गः कखङ्ग चवर्गः चछय टवर्गः टठ ढ तवर्गः तथ दधन पवर्गः पपवम यरलव अन्तस्थवर्ण शशसः ऊष्मवर्ण। तो अष्ट एवमपि अस्ति। तो ऊष्माणः चत्वारि चत्वारः वर्णाः ऊष्माणः चत्वारः वर्णाः अन्तस्थाः। तो पंचविंशति धन अष्ट अर्थात त्रयस्त्रिंशत् व्यञ्जनानि भवन्ति। एवं सम्पूर्ण वर्णानां माला वर्णमाला अत्र वयं पश्यामः वर्णमाला कथं भवति। शुद्धरूपं किमस्ति व्यञ्जनस्य? हलन्त हलन्त वदामः। हलन्त अर्थात हल व्यञ्जनस्य अपरं नाम अस्ति हल। स्वरस्य अपरं नाम अस्ति अच द्वितीयं नाम। यदि कश्चित् वदति स्वरः कश्चित् वदति अच तो समान अर्थ। कश्चित् वदति व्यञ्जनं कश्चित् वदति हल समान अर्थ। यवरल शशसः। तो पंचविंशति धनम अष्ट त्रयस्त्रिंशत् वर्णाः व्यञ्जनानि कथ्यन्ते। प्रश्नः भवति कति व्यञ्जनानि? त्रयस्त्रिंशत् व्यञ्जनानि भवन्ति। पुनश्च अयोगवाहः येषां गणना न भवति। वर्णमाला मध्ये बहिस्तात् एतेषां गणना बहिस्तात् अस्ति। आन्तरिक गणना न अर्थात न नास्ति न भवति। योगः यस्य योगः न भवति यस्य योजनं न कुर्मः। त्रयस्त्रिंशत् अतिरिक्त वर्णाः अयोगवाः चत्वारः। के अनुस्वारः यथा अंग वयं वदामः। तो केवलम् अंग नास्ति। मंदिरम अंकनी इत्यादि किमपि यदि वदामः तर्हि अनुस्वारः आगच्छति। विसर्गः यथा नमः अथवा प्रातः यदा वदामः तो विसर्गः आगच्छति। जिह्वामूलीयः कः भवति? कवर्गः अस्ति। तो कवर्गस्य आरम्भे अक्षरद्वयं तस्य किञ्चित् भिन्न प्रकारेण उच्चारणं भवति। यदा विसर्गस्य ह ध्वनि आगच्छति तो अर्ध विसर्गः अत्र आरम्भे एव वक्तव्यं। हक् हक् एवं उच्चारणं यदा भवति तर्हि जिह्वामूलीयः नाम। पुनश्च प वर्गे अक्षरद्वयं स्वीकुर्मः। प फ आरम्भे ह अर्धः हकारः हप् हप् यदा वदामः तर्हि तस्य नाम उपधमानीयः। तो जिह्वामूलीयः कख उपधमानीयः कफ अर्थात गणना भवति। अयोगवाः चत्वारः भवन्ति। तो वर्णानां स्वरूपम् अत्र परिचिनुमः। वर्णानां स्वरूपः कथं चलति। अत्र पश्यतु अग्रे अपि वर्णाः भवन्ति। तेषां नाम अस्ति मूल अक्षराणि ते न सन्ति संयुक्त अक्षराणि सन्ति। यथा क्ष क्ष। तो अत्र छाता छत्रम रक्षा रक्षा। तो क उच्चारणे क आगच्छति आरम्भे रक्षा रक्षा
विभाग रक्षा सुरक्षा सुरक्षा रक्षा एवं अस्माकं दोषः अस्ति उच्चारणे वस्तुतः क श अ अस्ति रक्षा रक्षा अपि वदामः रक्षा सुरक्षा एवं शुद्ध उच्चारणं कुर्मः यदा तस्य निर्माण विषये वयं जानीमः संयुक्त वर्णस्य निर्माणः कथं भवति क श द्वयोः मेलनेन क्ष भवति तथैव य अशुद्ध उच्चारणं कुर्वन्ति ज्ञ ज्ञ गमला ग नास्ति अत्र ज अस्ति आरम्भे ज अस्ति अतः ज्ञ ज्ञ ज्ञान ज्ञान तो उच्चारणे अस्माकं परिष्कारः भवेत् तस्य घटकाः संयुक्त वर्णानां घटकाः के य य य अ अर्थात घटकत्रयम् त्र त र अ घटकत्रयम् त्र तो अत्र संयुक्त वर्णाः उच्चारणं संस्कृत भाषा शुद्ध परिशुद्धा तो यदि अक्षराणां निर्माण विषये वयं जानीमः तर्हि शुद्ध उच्चारणं कर्तुं समर्थाः भवेम द्य द य अ द्य विद्या ध द ध अ उद्धरणम् उद्धरणम् उद्धारम् तो ब्र यथा ब्रह्म ब्रह्म ह्य ह्य अर्थात हिंदी भाषा में जानाती बीता हुआ कल ह्य ह य अ ह्य श श र अ श श श्रीमान श्री श्री उच्चारणे अपि एवं कुर्मः तालव्य श अस्ति तालु स्थानात् कण् उच्चारण स्थानम् अस्ति तालु तो जिह्वा दन्तान् न स्पृशेत् जिह्वा यदि दन्तान् स्पृशति तर्हि अशुद्धम् उच्चारणं सम्भवति श श जिह्वा मध्ये गच्छति जिह्वा दन्तान् न स्पृशति तदा शुद्ध उच्चारणं श द्व द म अ यथा पद्म पद्माकरः पद्माकरः ह्र ह्रास ह्र ह र अ ब द अ त्वे द व ए हम तो अर्ध अर्थात हलन्त अस्ति ह म हलन्त अ अथवा आरंभे अपि ब्राह्म ब्राह्म इत्यादि विषय वयं जानीमः वर्ण विच्छेदः कुर्मः तर्हि पृथक् पृथक् मूल मूल वर्णं तत्र स्थापयामः धनं धनं कृत्वा तस्य विच्छेदनं कुर्मः यथा सन्धि विच्छेदः भवति तथैव वर्ण विच्छेदः कथं भवति अत्र पश्यतु कः पठति देख दृष्ट्वा पठन्तु कविता अग्रवाल पठतु पठतु आम् महोदय क धन स धन अ धन स धन र धन ई क्षत्रियः ज ज्ञानम ज धन पठतु धन आ धन न धन आ धन म त्रिशूलम क धन र धन ई धन स धन उ धन ल धन आ धन म। अन्य जना और कोई पढ़े मुकेश जी पढ़े विद्यालय वा धन ई धन
द धन य धन आ धन ल धन अ धन य धन अ विद्यालय अन्य जना राज्ये किमस्ति रजनीश जी पठतु बुद्धि ब धन उ धन द धन ध धन इह दिव्या द्विवेदी पठतु ब्राह्मणः बा धन रा धन आ धन है धन मैं धन ए अक्षरद्वयम् इतोपि अस्ति चलतु अश्वनी जी अश्वनी ह धन य धन अह हय यह अर्थात बीता हुआ कल श्वः अर्थात आने वाला कल श्वः वयम जी सर्वे आगमिष्यामः तो ह्रस्व स्वराः दीर्घ स्वराः प्लुत स्वराः स्वराणाम् अपि भेदत्रयम् भवति कथं भवति एक मात्रा ह्रस्व स्वराः द्विमात्रा दीर्घ स्वराः त्रिमात्रा प्लुत स्वराः अतः ओम यदा वदामः तर्हि ओ मध्ये त्रीणि अर्थात तीन गिनती तत्र लिखामः म ओम ओ उच्चारण दीर्घ काल पर्यन्तं त्रिगुणित कालः त्रिगुणित समयः अपेक्षितः ह्रस्व स्वराः पठतु महोदय आम पठतु वदतु अहं पठामि अहम पठामि वदतु अ इ उ रि लृ उत्तमम् तो अधः किम् अस्ति आदित्य तिवारी जी पठतु एकवारम् एक मात्रा भवेत् ह्रस्व द्विमात्रो दीर्घम् उच्यते त्रिमात्रा इत्यादि प्लुत तो तत्र नियमः वदति पाठकः किम् अस्ति चलति तो अन्य जनः वदतु पवन मिश्रा वदतु अ इ उ रि लृ स्वरांच स्वरा अस्तु अग्रे चलामः प्लुत स्वरा सत्यानंद जी पठतु आम् महोदय अ इ उ रि लृ ए ऐ ओ औ आम् महोदय तो महोदय लृ अपि प्लुता भवति भवति केवल दीर्घ न भवति आम् केवल दीर्घ न भवति ह्रस्व भवति दीर्घ व्यवहारे आगच्छति लृ तु व्यवहारे वेदे आगच्छति अर्थात प्लुत स्वराणां प्रयोगः न्यूनः अस्ति अथवा वेदे अस्ति तो न्यूनता कारणात् वयं न जानीमः आम् महोदय त्रिमात्रा कालिकः प्लुत स्वरः प्लुत स्वराणाम् उच्चारणार्थं त्रिमात्रा कालः आवश्यकः यथा दूराद उद्धृते प्लुत भवति दूर से बुलाने में किसी को बहुत दूर से आवाज लगा रहे हैं तो उस समय जो कुछ आवाज निकलती है देर तक गुंजायमान होती तो समय भी अधिक लगाना पड़ता है वक्ता को तो वो प्लुत स्वर का उच्चारण जैसे हे कृष्ण ड़ में जो आकार है वह बहुत देर तक बोला गया तो अ तीन जो लिखा हुआ है तीन लिखना उसका
नियम है तभी पहचान में आएगा कि यह प्लुत है। यानी 3 वो संकेत दे रहा है। जैसे वेदों का हम मंत्र या वेद की ऋचाएं जब उच्चारण करते हैं तो हाथ से भी कहाँ प्लुत है उसका उच्चारण, अथवा और भी भेद है, यहाँ नहीं सिखाया गया है। उदात्त स्वर, अनुदात्त स्वर, स्वरित, उदात्त, अनुदात्त और स्वरित, तो 3 भेद उसके भी हो जाते हैं। तो हाथ संचालन के, हस्त संचालन विधि से वेद पाठी ब्राह्मण उस वेद का उच्चारण, उन ऋचाओं का उच्चारण करते हैं। तो संकेत वहां भी है, हाथ से भी संकेत है, और यहाँ लिखने में संकेत है 3 से कि प्लुत स्वर आ जाएगा। प्लुत स्वराणाम उच्चारणार्थम त्रिमात्रा काल आवश्यक, अर्थात बहुत शीघ्रता अत्र न करणीय। ई, हे राही इत्यादि। हे रथी, तो उच्चारणम दीर्घकाल पर्यंत। अत्र अस्ति ह्रस्वस्वराः 5, दीर्घस्वराः 8, प्लुत्स्वराः वदतु। प्लुत्स्वराः कति सन्ति? 9। तो 13 9 कति संख्या? 22। 22 संख्या भवति स्वराणाम्। आम आम महोदय। व्यञ्जनानि, स्पर्श व्यञ्जनानि। कादयो मावसानाः स्पर्शाः, क आरभ्य म पर्यन्तं यदा पठामः तर्हि स्पर्शवर्णाः भवन्ति। तो अत्र स्पर्श व्यञ्जनानि, व्यञ्जनानि, अन्तस्थ व्यञ्जनानि 4 अथवा 4 व्यञ्जनानि, 4 अक्षराणि अन्तस्थ व्यञ्जनानि कथ्यन्ते। कानि कानि? यर लव। ऊष्म व्यञ्जनानि कानि कानि? श श स ह, श श स ह। अयोगवाहः अत्र 2 लिखितमस्ति, तत्र 4 अयोगवाहः, अत्र 2 अस्ति। हम अर्थात विशिष्ट रूपेण, प्रमुख रूपेण व्यवहारे आगच्छन्ति 2। व्यवहारे अयोगवाहाः आगच्छन्ति हम परन्तु अयोगवाहाः ये विसर्गः अनुस्वारः पुनश्च किं भवति? जिह्वामूलीयः। जिह्वामूलीयः अर्थात आरंभे, क वर्गस्य आरंभे अक्षरद्वयम्, आरंभे अर्ध विसर्ग सदृश उच्चारणं कुर्मः। तो किं भवति? अर्ध विसर्ग सदृश अर्थात हक, हक, पुनश्च उपधमानि हप हप इत्यादि उच्चारणं, तस्य चिह्नम् अपि भवति। अर्धचन्द्राकार उपरि गच्छति, अर्धचन्द्राकार अधः विपरीत क्रमेण। तो चिह्नद्वयम् आरंभे लिखामः, चिह्नं दत्त्वा क, तो हक अर्थात विसर्गस्य अत्र बिन्दुद्वयम् अस्ति, तो तत्र बिन्दुद्वयं न भवति, तत्र अर्धचन्द्राकारः, यथा द्वितीया चन्द्रः भवति तथैव उपरि अधः अपि। तो तस्य नाम उपधमानीयः अथवा पफ भवति, उपधमानीयः, कख जिह्वामूलीयः। अत्र गणना अस्ति। आहत्य अर्थात सर्वेषां मेलयित्वा, सर्वान् मेलयित्वा
अर्थात संपूर्ण संख्या आहत्य संपूर्ण संख्या अस्ति 8 कथम स्वराः त्रयोदश स्पर्श व्यंजनानि 25 अन्तस्थाः 4 उष्माणः 4 अयोग्वाः 2 कुत्रापि 4 भवन्ति परन्तु अत्र 2 लिखितमस्ति तो आहत्य 8 यदि अयोग्वाः 4 तर्हि 50 भवति पुनश्च अक्षरद्वयम् अपि वृद्धिः अस्ति यदि कश्चित् वदति अंग्रेजी भाषा समृद्धा अस्ति कथम असमृद्धा अस्ति अंग्रेजी भाषा समृद्धा नास्ति अर्धमेव तत्र अक्षराणि भवन्ति 26 अक्षर अत्र 52 अक्षर भवति 250 अक्षराणि भवन्ति संस्कृते तो आहत्य अत्र गणना 48 लिखितमस्ति तो माहेश्वर सूत्राणि अत्र आगत एवमस्ति मम द्वितीय कक्षा अपि अस्ति 8 तो समयः न अवशिष्टः भवन्तः तत्र अपि आगन्तुं शक्नुवन्ति परन्तु लिंक पृथक् भविष्यति तो लिंक पृथक् भविष्यति अतः इदानीं शान्तिमन्त्रं वदामः ओम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे पश्यन्तु मा कश्चित् और अधिक से अधिक संख्या में आए अभी बहुत कम लोग आए हैं तो इसके बाद लिंक भी चला जाएगा तो 8 बजे से 9 बजे पुनः यही कक्षा चलेगी द्वितीय स्तर की दूसरे लोग आए हैं इसमें आप लोग भी बीच में आ भी सकते हैं उसमें आज उद्घाटन उसका है आज अगर लिंक नहीं मिला है तो या मिला होगा कुछ लोगों को तो अस्तु चलाम नमो नमः गुरुजी मिल गए तो आ सकते हैं नमो नमः दिया जाएगा सादा प्रणमामि नमो नमः शुभरात्रि कल कितना टाइम में है सर जी कल का लिंक ये वर्ग समाप्त होगा दूसरा वर्ग 1 घंटे का चलेगा 9 बजे तक ये 7 से 8 है ना 8 से 9 यही कक्षा पुनः चालू होगी नहीं अपना कल कभी है हाँ कल भी अपना वर्ग लोग आज भी आ सकते हैं नहीं कल वर्ग कितने बजे है अपना ये कक्षा 7 बजे से ही चलेगी रोज 27 तारीख थैंक तक यू है आपके वदतु सत्यानंद भैया हाँ कथमस्ति कैसे हो अस्तु, अग्रे। बढ़िया है नमो नमः